ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಇಂದು ನಾವು ಲಕ್ಷ್ಮೀ ಶರಣಾಗತಿ ಸ್ತೋತ್ರವನ್ನು ಕಲಿಯೋಣ ತಾಯಿಯ ಪಾದಗಳಲ್ಲಿ ತನ್ನನ್ನು ಸಂಪೂರ್ಣವಾಗಿ ಸಮರ್ಪಿಸಿಕೊಂಡವನಿಗೆ ಸಂಪತ್ತು ಮತ್ತು ಆಯುಷ್ಯ ಆರೋಗ್ಯದ ಕೊರತೆ ಎಂದಿಗೂ ಉಂಟಾಗುವುದಿಲ್ಲ ಹಾಗಾಗಿ ನಾವು ಇಂದು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶರಣಾಗತಿ ಸ್ತೋತ್ರವನ್ನು ಕಲಿಯೋಣ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶರಣಾಗತಿ ಸ್ತೋತ್ರ ಜಲದೀಶ ಸುತೆ ಜಲಜಾಕ್ಷ ವೃತ್ತೆ ಜಲ दिव्यमते निवासरते शरणं शरणं वरलक्ष्मि नमः प्रणता किल देव पदाब्जयुगे भुवना किल पोषणश्रीविभवे नवपङ्कजहार विराजगले शरणं शरणं गजलक्ष्मि नमः घन भीकर काष्टविनाशकरि निज ऋणमोचनि पावनि सौख्यकरि शरणं शरणं धनलक्ष्मि न अतिभीकर विनाशकरि जगदे कशुभङ्करि धान्यप्रदे सुखदायिनि श्रीफल दानकरि शरणं शरणं शुभलक्ष्मि नमः सुरसङ्घ शुभङ्करि ज्ञानप्रदे मुनिसङ्घप्रियंकरि मोक्षप्रदे नरसंघ जयंकरि भाग्यप्रदे शरणं शरणं जयलक्ष्मि नमः परिसेवित भक्तकुलो धरिणी परिभावितदासजनो धरिणि मधुसूदनमोहिनि श्रीरमणि शरणं चरणं तव लक्ष्मि नमः शुभदायिनि लक्ष्मी नमो वरदायिनि श्रीहरिलक्ष्मि नमः सुखदायिनि लक्ष्मी नमो शरणं चरणं सततं चरणम् वरलक् जय लक्ष्मि नमो गजलक्ष्मी नम जय षोडशलक्ष्मि नमोऽस्तु नमो शरणं शरणं सततं शरणं दीनार्तिविच्छेदिनि सर्वैश्वर्यप्रदायिनि सुखकरी दारिद्रविध्वंसिनि नानाभूषितभूषणाङ्गि जननी क्षीराब्धि कन्यामणि देवी परप्रदे लक्ष्मी सदा पाहि मां सद्यः प्रफुल्लसरसीरुहपत्रनेत्रे हारिद्रले पितसुकोमलश्रीकपोले पूर्णेन्दुबिम्बवदने कमलान्तरस्ते लक्ष्मी त्वदीव चरणौ चरना। शरणं प्रपद्ये भक्तान्तरङ्गागतभावविदे नमस्ते रक्ताम्बुजातनिलये स्वजनानुरक्ते मुक्तावलीसहितभूषणभूषिताङ्गी लक्ष्मी चरणौ शरणं प्रपद्ये क्षामादितापहारिणि नवधान्यरूपे अज्ञानगोरतिमिरापः ज्ञानरूपे दारिद्रदुःखपरिमर्दित भाग्यरूपे लक्ष्मीत्वदीयचरणौ शरणं प्रपद्ये चम्पालताबधरहासविराजवक्त्रे बिम्बादरेषु कपि काञ्चित मञ्जुवाणी श्रीस्वर्णकुम्भो परिशोभितदिव्यहस्ते लक्ष्मीत्वदीयचरणौ शरणं प्रपद्ये स्वर्गापवर्गपदविप्रदे सौम्यभावे सर्वागमादिविनुते शुभलक्षणाङ्गी नित्यार्चिताङ्ग्रियुगले महिमाचरित्रे लक्ष्मीत्वदीयचरणौ शरणं प्रपद्ये ज्वाज्वलकुण्डलविराजितकर्णयुग्मे सौवर्णकङ्कणसुशोभितपद्महस्ते मञ्जीरशिञ्जतसुकोमलपावनाघ्रे लक्ष्मीत्वदीयचरणं शरणं प्रपद्ये सर्वापराधशमनि सकलार्थधात्री पर्वेन्दुसोदरी सुपर्वगणाभिरक्षिन् दुर्वारशोकमय भक्तगणा वनेष्टे लक्ष्मी चरणं शरणं प्रपद्ये युक्ते आद्यन्तवर्णामय शोभितशब्दरूपे ब्रह्माण्डभाण्ड जननि कमलायताक्षी लक्ष्मी त्वदीयचरणौ शरणं प्रपद्ये श्रीदेवी बिल्वनिलये जय विश्वमातः आह्लाददात्री धनधान्यसुखप्रदात्री श्रीवैष्णवी द्रविणरूपिणी दीर्घवेणी लक्ष्मी त्वदीयचरणौ शरणं प्रपद्ये आगच्छ तिष्ठ तव भक्तगणस्य गेहे सन्तुष्टपूर्णहृदयेन सुखानि देहि आरोग्यभाग्य आरोग्यभाग्यमकलङ्कशांसि देहि लक्ष्मीत्वदीयचरणं शरणं प्रपद्ये मकलङ्क यशांसि देहि लक्ष्मीश्वदीयचरणं शरणं प्रपद्ये श्री आदिलक्ष्मिशरणं शरणं प्रपद्ये श्री अष्टलक्ष्मिशरणं प्रशरणं प्रपद्ये ಶ್ರೀ ವಿಷ್ಣು ಪತ್ನಿ ಶರಣಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ ಲಕ್ಷ್ಮೀ ತ್ವದೀಯ ಶರಣಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶರಣಾಗತಿ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕ ಎಲ್ರಿಗೂ ಲೈಕ್ ಆದರೆ ಈ ಶ್ಲೋಕಕ್ಕೊಂದು ಲೈಕ್ ಮಾಡಿ ಮತ್ತು ನಿಮಗೆ ಕಾಮೆಂಟ್ಸ್ ಮಾಡಬೇಕು ಅಂತಂದರೆ ಕಾಮೆಂಟ್ಸ್ ಮಾಡಿ ಈ ಚಾನೆಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ಧನ್ಯವಾದಗಳು